अद्य अहं गडचिरोली इत्यत्र गोण्ड्वाना विश्वविद्यालये वर्ते। तस्मात् अत्र अन्तर्जालसम्पर्कव्यवस्था किञ्चित् क्लिष्टतमा अस्ति। अत्रैव केचन क्लेशाः भवितुमर्हन्ति। तथापि अत्र सम्पर्कमाध्यमं कथञ्चित् गृहीत्वा प्रविष्टोऽस्मि। आगामिषु एतस्य सम्यक् साधनं करिष्यामि। अधुना अग्रे विषये प्रवेशात् पूर्वं श्रीमता धवल पटेल महोदयेन केचन प्रश्नाः पृष्टाः सन्ति। तान् प्रश्नान् प्रथमम् अहं स्वीकरोमि। तासां प्रश्नानां समाधानानि वक्तुम् अहं प्रयते। तदनन्तरं च पुनः अग्रिम प्रविश। आचार्य क्षम्यतां, भवतः वाणी मध्ये मध्ये भग्ना भवति, अतः सम्यक् कनेक्षन् नास्ति चेत् चलच्चित्रं स्थगितुं शक्यते, तेन किञ्चित् स्पष्टता भवति वाण्यां। क्षम्यताम् आचार्य। एवं भवति वा? इदानीं वाणी स्पष्टा अस्ति वा? आम् आम् सर्, आम्, प्रवाहशीला अस्ति। प्रथमप्रश्नः, तत्त्वज्ञानान् निःश्रेयसप्राप्तिर्भवति, तत्त्वज्ञानस्य कारणत्वं निःश्रेयसस्य कार्यत्वं च उक्तम्। अत्र कार्यभूतस्य निःश्रेयसस्य कथं नित्यं समर्थते वैशने। एवं पूर्वमपि अयं प्रश्नः कृतः। वस्तुस्तु निःश्रेयसस्य वैशेषिकदर्शनरीत्या नित्यत्वं नास्ति। निःश्रेयसं तावत् कार्यभूतमेव। अतः तत् कार्यभूतमेव निःश्रेयसं सर्वजन्यानि सर्वाणि कथम् अभूतः भवति पूर्वं यदि आयते तस्यम् इति मोक्षस्य नित्यत्वं वेदान्ते नित्यत्वं न। तस्मात् तत्र तत्त्वज्ञानं कारणम् निश्चितस्य कार्यस्य स्वीकार दोषः अस्ति इति अभिप्रायः। अत्र नीलभद्र शर्मा किमपि प्रष्टुम् इच्छति? कः प्रश्नः? अधुना भ्रातः नीलभद्र भ्राता, भवान् अधुना प्रष्टुं शक्नोति अन्म्यूट् कृत्वा। अस्तु। द्रव्यवात् सामवाय इति सिद्धः। क्षम्यताम्, आचार्यस्य नेट् कनेक्षन् गतम् इति भाति। कापि समस्या आपतिता मध्ये, किञ्चित् तिष्ठन्तु। धन्यवादाः।
श्रूयते यस् मध्ये आम् सर् किन्तु अधुनापि वाणी भग्ना एव भवति सर् इट्स् नाट् फ्लोयिङ्ग् इट् इस् गेटिङ्ग् हिण्डर्ड् इन् बिट्वीन् इट्स् नाट् कण्टिन्यूस् इदानीं we are somehow idanim samyak we are somehow able to form the sentence and understand but tat madhye madhye evam antah gacchati punah bahirah we will try for 10 minutes. If any हाँ. problem continues, then we will see what to do. अत्र Yes, sir. अत्र वस्तुतः अस्मिन् नगरे एव कश्चन क्लेशः अस्ति। Oh. मम अस्मिन् नगरे एव कश्चन क्लेशः अस्ति। अद्य मयापि न ज्ञातम्। अन्यव्यवस्थाम् अहं कारयिष्यामि। अन्यव्यवस्थां कारयिष्यामि। वैफै व्यवस्थां कारयिष्यामि। न कारय अधुना मम मोबैल् द्वारा चालयन् अस्मि। आम् पश्यतु एकवारं पुनः मां कथयतु यदि कष्टं भवति चेत्। विशेषाणाम् अकार्यत्वं विशेषाः नित्यद्रव्यवृत्तयः भवन्ति। नित्यद्रव्ये भेदकरूपेण स्वीकृताः विशेषाः ते तावत् कार्यरूपाः न भवन्ति। अतः नित्यद्रव्याणि यदि नित्यानि भवन्ति तत् भेदकाः विशेषाः अपि नित्याः एव भवेयुः। यदि ते अनित्याः तर्हि भेदः गच्छति। यदि भेदः न तिष्ठति तर्हि नित्यद्रव्याणां भिन्नरूपेण स्थितिः न स्यात्। अतः नित्यद्रव्याणां भेदकरूपेण ये विशेषाः स्वीकृताः ते अपि नित्याः भवेयुः। अतः ते अकार्याणि अकार्यत्वं तावत् अङ्गीकरणीयं। तर्हि अकार्यत्वम् अङ्गीकरणीयं चेत् तत्र कथम् अङ्गीकरणीयमिति हेतुः कश्चित् उच्यते। तत्र वस्तुत्वे सति इत्यनेन पदार्थत्वे सति इत्यर्थः। पदार्थत्वं तावत् सर्वेषु पदार्थेषु अस्ति। द्रव्यगुणकर्माण्यत्वात् द्रव्यगुणकर्माण्यत्वं येषु पदार्थेषु अस्ति ते पदार्थाः नित्याः एव भवन्ति इति। उदाहरणं सामान्यसमवायः। सामान्यं नित्यं समवायोऽपि नित्यः। यथा सामान्यसमवायोः नित्यत्वं गुणकर्माण्यत्वे सति वस्तुत्वात् तथैव विशेषाणामपि नित्यत्वम् अकार्यत्वम् इति अर्थः। तत्र प्रश्नः कृतः सामान्यसमवायोः अकार्यत्वं सुष्ठुयुक्त्या स्थापितं कन्दलीकारैः विशेषविषये न स्पष्टम्। तदेव अत्र विशेषाणामपि सामान्यसमवायवत् नित्यत्वं नाङ्गीक्रियते चेत् तर्हि नित्यद्रव्याणां भेदकरूपेण स्वीकृतानां विशेषाणाम् अभावे अनित्यत्वे यस्मिन् क्षणे विशेषाः नष्टाः तस्मिन् क्षणे नित्यद्रव्याणि भिन्नानि न भवन्ति, भिन्नानि न तिष्ठन्ति। तदर्थं तेषां भेदकत्वं रक्षितुं विशेषाः नित्याः इत्येव स्वीकरणीयमिति युक्तिः। अन्यथा अनुमानेन यदि विशेषाणाम् अकार्यत्वं यदि न स्वीक्रियेत तर्हि नित्यद्रव्याणां भिन्नत्वेन उपस्थितिर्न स्यात् इति प्रतिकूलतर्कभयेन एतत् अनुमानेन विशेषाणाम् अकार्यत्वं सिद्ध्यति इति भावः। अर्थात् यदि विशेषाः अनित्याः स्युः तर्हि नित्यद्रव्येषु विशेषाणाम् अभावे अभिन्नत्वं स्यात्, भेदः न स्यात्, परन्तु भिन्नाः तिष्ठन्ति। तस्मात् विशेषाः नित्याः एव स्वीकरणीयाः इति तर्कः अपि अत्र योजनीयः। तत् तर्केण विशेषाणां नित्यद्रव्यवृत्तीनां नित्यत्वं सिद्धं भवति इति अस्माभिः चिन्तनीयम्। अत्र तदेव स एव प्रश्नः अत्र कृतः। नित्यत्वं विनाशरहितत्वं सामान्यादिषु तदुक्तमस्ति, परन्तु विशेषेषु का युक्तिः इति चेत् विशेषेषु एषा युक्तिः। अतः विशेषेषु एषा उषा एतत् स्पष्टमस्ति खलु? स्पष्टं श्रूयते खलु? अधुना सम्यक् श्रूयते सर्। यस् आचार्य, सम्यक् अस्ति। प्लीस् गो आन्। अत्र धवल पटेल महोदयः अस्ति चेत् तं
तत्र एतन्मध्ये आनयतु। सः किमपि प्रष्टुम् इच्छति चेत् प्रष्टुं शक्नोति। अन्म्यूट् करोतु। आम् सर् पैनलिस्ट मध्ये आनीतवती, सः किमपि कर्तुं शक्नोति स्वयं। नमो नमः आचार्य। नमो नमः। इदानीं विशेषाणां विषये स्पष्टं जातं वा? स्पष्टं जातं। धन्यवादः। तर्हि वयम् अग्रे परत्वापरत्वविचारे गच्छामः। संयुक्तसंयोगाल्पीयस्थ भूयस्थयोरेव परापरव्यवहारहेतुत्वात् परत्वापरत्वे न स्तः इति केचित्। तन्न भिन्नदिक्सम्बन्धिनोः सत्यपि संयुक्तसंयोगाल्पीयस्तु भूयस्थ सद्भावे सत्यपि च द्रष्टुः शरीरापेक्षया निष्कृष्ट विप्रकृष्ट बुद्ध्युत्पादे परस्पर प्रत्ययाभावात्। न्यायकन्दल्यां किं विवृतम् इति प्रथमं पश्यामः। तत्र परत्वापरत्वे इति गुणौ परत्वम् अपरत्वं च इति गुणत्वेन स्वीकृतौ। कालतः परत्वं कालतः अपरत्वं, देशतः परत्वं देशतः अपरत्वं च इति एते न स्तः इति केषाञ्चन मतं। किमर्थम्? परः अयं तत्साभि परत्वापरत्वे स्वीकृते। तर्हि तत् अन्येन क्रमेण भवितुमर्हति वा इति चेत् परत्वापरत्वे विहायापि तद्विनापि संयुक्तसंयोगाल्पीयस्तु भूयस्थयोः तत्र संयोगस्य अल्पीयस्त्वं भूयस्त्वं पुरस्कृत्य यथा उदाहरणम् अयं परः इति उच्यते। यस्य कालसंयोगः भूयः भूयान् अस्ति सः परः, यस्य कालसंयोगः अल्पः सः अपरः। एवं संयुक्तस्य कालस्य संयोगः अल्पो वा दीर्घो वा इत्यनेन एव संयोगस्य अल्पत्व भूयस्त्वेनैव भूयस्त्वाभ्यामेव संयोगस्य भूयस्त्वं चेत् परत्वं संयोग परव्यवहारः, संयोगस्य कालसंयोगस्य अल्पत्वं चेत् अपरव्यवहारः इति व्यवहारनिर्वहणं तावत् संयोगेनैव सम्भवति, संयोगम् आश्रित्यैव सम्भवति। पृथक् परत्वस्य अपरत्वस्य स्वीकारः नापेक्षितः इति अभिप्रायः। एवमेव दिक्कृत स्थलेपि दिशां संयोगः दिशः संयोगः यत्र अल्पीयान् भवति तत्र अपरः इति व्यवहारः, दिशः संयोगः यत्र भूयान् भवति तत्र परव्यवहारः इत्यनेन परापरव्यवहारः केवलं संयोगेनैव कर्तुं शक्यते चेत् किमर्थं परत्वापरत्वम् इति पृथक् गुणः कश्चित् स्वीकृतः, गुणद्वयं स्वीक्रियते इति प्रश्नः। तन्न भिन्न दिक् संबन्धिनोः सत्यपि संयुक्त संयोगाल्पीयस्त्व भूयस्त्व सद्भावे सत्यपि द्रष्टुः शरीरापेक्षया सन्निकृष्ट विप्रकृष्ट बुद्ध्योरुत्पादे परापर प्रत्ययाभावात्। तत्र समाधानं न्यायकन्दलीकारेण उच्यते। भिन्न दिक् संबन्धिनोः भिन्न एकस्यामेव दिशि पदार्थद्वयं नास्ति। पूर्वस्यां दिशि कश्चन पदार्थः, अपरस्यां दिशि कश्चन पदार्थः। एवं दिग्भेदः तत्र कश्चिदस्ति तयोः पदार्थयोः मध्ये। संयुक्त संयोग अल्पीयस्तु भूयस्तु सद्भावे सत्यपि अर्थात् संयुक्तः यः दिक् संयुक्ता या दिक् तत् संयोगस्य अल्पीयस्त्व भूयस्त्व सद्भावेपि द्रष्टुः शरीरापेक्षया
यः द्रष्टा अस्ति तच्छरीरापेक्षया सन्निकृष्ट विप्रकृष्ट बुद्धोरुत्पादे सत्यपि च द्रष्टुः शरीरापेक्षया सन्निकृष्ट विप्रकृष्ट बुद्धोः उत्पादे। यतः द्रष्टा क्वचित् तिष्ठति, पूर्वस्यां दिशि कश्चन पदार्थः, पश्चिम दिशि कश्चन पदार्थः वर्तते। तत्र द्रष्टुः यत् शरीरं तदपेक्षया सन्निकृष्टं किञ्चिदस्ति, विप्रकृष्टं किञ्चिदस्ति। एवञ्च सन्निकृष्ट विप्रकृष्ट बुद्धिरपि तत्र अस्ति। एवं विभिन्न दिशि पदार्थौ स्तः। संयुक्त संयोगः अपि अल्पीयस्थो भूयस्थोमपि अस्ति, परन्तु अयं यः सन्निकृष्टः अस्ति तस्मिन्नेव पदार्थे परप्रत्ययः जायते, विप्रकृष्ट पदार्थे अपरप्रत्ययः जायते इति स्यात्, परन्तु तथा प्रत्ययो नास्ति इति आपादनमत्र। किमर्थम् इति चेत् तत्र भवद्भिः किमुक्तं, परापर व्यवहारार्थं केवलं संयुक्त संयोगाल्पीयस्तु भूयस्तुमेव कारणम्। एवं चेत् संयुक्तं किं, संयुक्तं द्रव्यं दिक्, दिक् संयोगः यत्र अल्पीयान् अस्ति सः अपरः, दिक् संयोगः यत्र भूयान् अस्ति सः परः इति व्यवहारः भवद्भिः करणीयः। परन्तु कदाचित् सन्निकृष्टे वस्तुनि एव दिशः संयोगः यः वर्तते, दिक् संयोगः तस्य अल्पीयत्वाभावेपि परत्वव्यवहारः अस्ति। यतः तत् समीपे यः समीपतरं यः तिष्ठति तस्मिन्नेव विषये सन्निकृष्टे विषये अयम् अपरः इति, विप्रकृष्टे विषये अयं परः इति बुद्धिर्जायते। एवं सन्निकृष्टत्व विप्रकृष्टत्व बुद्धिस्तावदस्ति अधुना। स्वशरीरापेक्षया द्रष्टा स्वशरीरापेक्षया यः सन्निकृष्टः तस्मिन् विषये अपरः अयम् इति व्यवहरति, विप्रकृष्टे विषये अयं परः इति व्यवहरति। एतादृशबुद्धिस्तु सन्निकृष्टपर विप्रकृष्टबुद्धिस्तु जायते, परन्तु परापरबुद्धिर्न जायते। किमर्थं परापरबुद्धिर्न जायते? किमर्थं परापरबुद्ध्यर्थं बुद्धि उदयार्थं दिक् संयोगाल्पीयस्तु भूयस्त्व अपेक्षते। दिशां संयोगः यत्र अल्पीयस्त्वं, संयोगस्य यत्र भूयस्त्वं, तत्रैव परत्वम् अपरत्वम् इति व्यवहारः। परन्तु तत्र नास्ति अधुना। दिशां तावत् विभिन्न दिशि विद्यमानयोः पदार्थयोर्मध्ये एवं अल्पीयस्त्वं भूयस्त्वम् इति वक्तुं न शक्यते इत्यतः एकस्यामेव दिशि यदि पदार्थद्वयमस्ति तर्हि भूयस्त्वम् अल्पीयस्त्वम् इति संयुक्तदिशः अर्थात् प्राच्याः दिशः संयुक्तदिशः संयोगः कियान् अस्ति इति दृष्ट्वा अस्माभिः परत्वापरत्वव्यवहारः कर्तुं शक्यते। विभिन्नदिशोः विद्यमानयोः पदार्थयोर्मध्ये सन्निकृष्टविप्रकृष्टव्यवहारसद्भावेपि संयुक्त संयोग अल्पीयस्तु भूयस्तयोः निर्वोढुम् अशक्यत्वात् परापरप्रत्ययः तथा निर्वोढुं न शक्यते। तस्मात् परापरप्रत्ययः केवलं संयुक्त संयोगस्य अल्पीयस्त्व महत्त्व भूयस्त्वेन निर्वोढुं न शक्यते इत्यत्र तात्पर्यम्। यतः कारणसद्भावेपि कार्याभावः तेन दर्शितः इति न्यायकन्दल्या स्थितिः। प्रश्नः कः इति पूर्वपक्षिणां मते भारतदेशस्थस्य कृते ईरानस्य परत्वं पाकिस्तानस्य अपरत्वम् उभयोः पश्चिम दिक्स्थितेः यथाक्रमं संयुक्त संयोग भूयस्त्वञ्च संयुक्त संयोग अल्पीयस्त्वमेव वृथा परत्वापरत्व कल्पना। न्यायकन्द्रीकारस्य मते तु इदं समान दिक् सम्बन्धिनोः भवति सत्यं। विभिन्न दिक् सम्बन्धिनोः कृते परत्वापरत्व कल्पना अनिवार्या एव। प्रश्नस्तु भारतदेशस्थस्य कृते ईरानस्य परत्वं म्यांमारस्य अपरत्वं परस्परं पश्चिम पूर्व दिक् स्थितेः किमर्थं न सिद्ध्यति ईरान पाकिस्तानवत्? अत्र प्रश्नः एवं कृतः, भारतदेशस्य कृते ईरान् अपि पश्चिमदिशि अस्ति, म्यांमार तावत् पूर्वदिशि अस्ति। विभिन्न दिशोः
मध्ये सम्बन्धं प्राप्नुवन्तः इमौ देशौ, तर्हि किमर्थं परत्वम् अपरत्वं न सिद्ध्यति इति प्रश्नः। सत्यं, तदर्थमेव परत्वम् अपरत्वम् अपेक्षितमिति। इरान पाकिस्तानयोर्मध्ये दिशि वर्तमानयोर्मध्ये तावत् परत्वम् अपरत्वम् अन्यव्यवस्थाया अपि वक्तुं शक्यते, परन्तु विभिन्न दिशोः वर्तमानयोः पदार्थयोर्मध्ये संयोगं गृहीत्वा परत्वापरत्वं वक्तुं न शक्यते इत्यतः परापरव्यवहारः कर्तुं न शक्यते इत्यतः परत्वम् अपरत्वम् इति गुण एव स्वीकर्तव्यः इत्यत्र तात्पर्यम्। एवञ्च परत्वापरत्वगुणयोरभावे विभिन्न दिग्वर्तिनोः पदार्थयोर्मध्ये परापरव्यवहारः अशक्यः स्यात् इति तर्कः। अत्र तर्के नायकण्डलीकारस्य तर्कः तावत् सुदृढः इति मन्ये। प्रश्नस्य आशयः कः तर्हि इदानीं? पुनरेकवारं भवान् प्रश्नं वक्तुं शक्नोति यदि you can tell me what is the yes sir, the objection which was raised by the Purva Paksh was that there is no need for paratva aparatva separate gunas. That can be done by whether it is near or far in time or space. Yes. संयुक्त संयोगाल्पीयस्त्व भूयस्त्वेनैव व्यवहारः शक्यः इति पूर्वपक्षस्य आशयः। And the Nyaya Kandlikar rejects it by saying that this applies only when both the objects are in the same direction from the drashtu. So let's say if I am standing in Bharat and I see Pakistan and Iran both are in the Paschim direction. In that case, Iran is per and Pakistan is upper. So there is no issue. But by the same logic, Iran is on the western side, Myanmar is on eastern side, Iran is farther, Myanmar is nearer. So the far and near qualities remain in Iran and Myanmar also. So in that case, what would be the logic of Nyaya Kandlikar? This is the question. On the same direction, it is understandable, but on the opposite directions, the quality of nearness or farness do not change by the change in the direction. Yes, I tell you this. Here, the reply of Nyaya Kandlikara is this. See, he holds that in the same direction you can have many objects and which are far and which are near. But in the different directions we have vyavahara. Para apara iti vyavaharastu siddha. विभिन्न दिङ्मध्ये विभिन्न दिशोः वर्तमानयोः पदार्थयोरपि परापर व्यवहारस्तु लोके भाषायाम् अस्ति। तत् निराक्रियते। एतादृश परापर व्यवहारस्तु अस्ति, परन्तु व्यवहार निर्वहणं संयोगस्य संयुक्त संयोग अल्पीयस्तु भूयस्त्वेन कर्तुं नैव शक्यते। किमर्थम् इत्युक्ते संयुक्तः कः इति भवद्भिः वक्तव्यं। संयुक्तः दिक् पदार्थः इति वक्तव्यं। दिक् पदार्थः तावत् एक एव पदार्थः दिक् पदार्थः अत्र न स्वीक्रियते। एका या दिक् अस्ति सा दिक् तावत् उपाधि निराश्रया उपाधि भिन्ना या नास्ति तस्याः आश्रयेण परापर व्यवहारस्तु न शक्यते। एका एव दिक् स्वीकर्तव्या नाम पश्चिमा दिक् उपाधि भिन्ना या पश्चिमा दिक् स्वीकर्तव्या संयुक्त शब्देन अथवा पूर्वा दिक् स्वीकर्तव्या। एवञ्च संयुक्त शब्देन यदि पश्चिमा दिक् स्वीक्रियते तर्हि तत्संयोगस्य अल्पीयस्तु भूयस्त्वेन मायम्नार् इत्यत्र अथवा पाकिस्तान् इत्यत्र च भेदः कल्पयितुं न शक्यते। किमर्थम्? एकत्र पूर्वदिक् संयोगः अस्ति, अपरत्र पश्चिमदिक् संयोगः अस्ति। तर्हि संयुक्त संयोगाल्पीयस्तु भूयस्त्व व्यवस्थया परापर व्यवहारः तत्र निर्वोढुं न शक्यते। You cannot handle the parapara the connotation on the basis of the sanyukta sanyoga. Instead, you should say, you must accept that these two places are connected with different directions, yet they have parapara vyavahara. We have parapara vyavahara in them. To handle this, you need to introduce paratva and aparatva.
this paratva and aparatva is totally new introduction, new concepts to handle only parapara vyavahara. We are not handling them through the sanyoga, because sanyoga is incapable to handle such issues, because sanyukta sanyoga cannot be the base for parapara vyavahara in the case of Myanmar and Pakistan. Your argument. Therefore, yes, they are sir. Now it is quite clear that because the Sanyukta Sanyoga Vyavahara in one case exists with Paschimadik, and in the other case it is with the Purvadik. So it's not the same object with which we compare. Right. Thank you. Thank you. Correct. This is what the Nayakandalikaras Ashaya. Yes. Yeah. The questions are really great. Very sukshma prashnaः सन्ति. परन्तु ईषदिव अस्माभिः तत्र ध्यानं दातव्यं तत्र उत्तराणि प्राप्यन्ते. Thanks for nice questions. The panchama prashnaः त्रयाणां प्रत्यक्षत्व रूपवत्व द्रवत्वानि प्रशस्तपादभाष्यम् इति त्रयाणां प्रत्यक्षत्व रूपवत्व द्रवत्वानि त्रयाणां नाम आद्यत्रयाणां द्रव्यगुणकर्मणां प्रत्यक्षत्वं रूपवत्वं त्रयाणाम् इत्युक्ते चित्युदकतेषां द्रव्याणां क्षितिः अप तेषां त्रयाणां प्रत्यक्षत्वं रूपवत्वं द्रवत्वं च अस्ति इति उक्तं सत्यं. न्यायकन्दल्यां तत् विवृतं त्रयाणां चित्युदकतेषां प्रत्यक्षत्वं इन्द्रियज ज्ञान प्रतिभास समानता न तु महत्वादिकारणयोगः. रूपवत्वम् इत्यस्य उदरुक्तत्व प्रसंगात् ननु आत्मनोऽपि प्रत्यक्षत्वमस्ति सत्यं बाह्येन्द्रियापेक्षया त्रयाणां प्रत्यक्षत्वम् इत्युक्तम्. अत्र विवरणं न्यायकन्दलीकारेण दत्तं त्रयाणां चित्तिकतेषां प्रत्यक्षत्वम् इत्युक्ते बहिरिन्द्रियजन्य ज्ञान प्रतिभासमानता प्रतिभासमानत्वं नाम विषयत्वम् अर्थात बहिरिन्द्रियजन्य ज्ञान विषयत्वं बहिरिन्द्रियजन्य ज्ञान विषयत्वं प्रत्यक्षत्वम् इति स्वीकर्तव्यं. न तु प्रत्यक्षत्वं नाम महत्वस्तुनि एव प्रत्यक्षत्वं स्वीकृतम्. अणुवस्तुनि प्रत्यक्षत्वं क्षित्यणुषु वा उदकाणुषु वा तेजः परमाणुषु वा प्रत्यक्षत्वं नैव स्वीकृतम्. अतः इन्द्रियजन्य ज्ञान विषयत्वरूपं प्रत्यक्षत्वमेव स्वीकरणीयम् अत्र, न तु महत्वादिकारणयोगः. महत्वादिकारणयोगः महत्वादिकारणवत्वम् अर्थात् प्रत्यक्षत्वं नाम किंचित् द्रव्यं प्रत्यक्षं भवति यदि महत् भवति तर्हि महत्त्वं यत्र अस्ति तदेव प्रत्यक्षं भवति इत्यतः तावत्पर्यन्तं भवद्भिः न गन्तव्यम्. यदि गम्यते तर्हि परमाणुषु न भवति. अतः प्रत्यक्षत्वं नाम बहिरिन्द्रियजन्य ज्ञान विषयत्व योग्यत्वम् अथवा बहिरिन्द्रियजन्य ज्ञान विषयत्व जातिमत्वम् इति जातिमत्वपर्यन्तं तथैव प्रतिभासमानता इति उक्तं. जातिमत्वपर्यन्तं गन्तव्यं. महत्त्वं तत्र न स्वीकर्तव्यं. किमर्थमिति चेत् रूपवत्वम् इत्यस्य पुनरुक्तत्वप्रसङ्गात्. किमर्थमित्युक्ते रूपवत्वम् इत्यस्य अग्रे प्रत्यक्षत्वम् उक्तं रूपवत्वम् उक्तं. रूपवत्वम् इति यदि उच्यते तर्हि रूपमहत्त्वयोः यतः प्रत्यक्षत्व कारणं यथा महत्त्वं भवति तथा रूपमपि भवति. यस्य रूपं नास्ति प्रत्यक्षं न भवति. यथा वायुः. The object which does not have any rupa cannot be grasped by the pratyaksha. Therefore, रूपवत्वम् इति पृथक् ग्रहणेन किं ज्ञायते? प्रत्यक्षत्वम् इत्यनेन प्रत्यक्षत्व कारणीभूत गुणवत्वम् इत्यस्मिन् अर्थे न स्वीकरणीयम्, अपि तु प्रत्यक्ष योग्यत्वपर्यन्तमेव स्वीकरणीयम् इति अर्थः ज्ञायते. अन्यथा रूपवत्वम् इति पुनरुक्तं. प्रत्यक्षत्वम् इत्यनेनैव यदि महत्त्वं ज्ञायते रूपवत्वमपि ज्ञायते
यथा प्रत्यक्षं किञ्चित् द्रव्यं प्रत्यक्षं चेत् महदपि भवति रूपवादपि भवति। तर्हि पृथक् रूपवत्वम् इति कथनस्य किं प्रयोजनं? पृथक् रूपवत्वम् इत्यस्य कथनस्य एतत् पुनरुक्तिवारणाय प्रत्यक्षत्वम् इत्यस्य भवद्भिः प्रत्यक्षकारणीभूत महत्तत्वादि योगः इति पर्यन्तं व्याख्यानं न करणीयं। प्रायशः न्यायकन्दलीकारस्य काले केनचित् व्याख्याकारेण एवं व्याख्या कृता, तदर्थं सः वारयति। प्रत्यक्षत्वं नाम बहिरिन्द्रियजन्य ज्ञानविषयत्वं मात्रं स्वीकर्तव्यं, न तु महत्तत्वादि प्रत्यक्षता कारणसंयोगः अपि न स्वीकरणीयः। अन्यथा रूपवत्वम् इत्यस्यापि पुनरुक्तिः भवति। रूपवत्वम् इत्येतदपि प्रत्यक्षत्वम् इत्यनेनैव गृहीतं, पुनः रूपवत्वम् इति ग्रहणं पुनरुक्तं स्यात् इति एकः प्रसङ्गः वारितः। द्वितीयः, ननु आत्मनो प्रत्यक्षत्वम् अस्ति चेत् सत्यम्, आत्मनः अपि प्रत्यक्षत्वम् अस्ति, परन्तु आत्मनः आन्तरिक मनोजन्य प्रत्यक्षविषयत्वम् अस्ति, बाह्येन्द्रियजन्य प्रत्यक्षविषयत्वम् आत्मनः नास्ति इति निवारणं कृतम्। प्रश्नः अत्र वैशेषिकदर्शने आत्मनः आत्मनां प्रत्यक्षत्वं कथं सिद्धम् आचार्यैः? अन्यतन्त्रेषु अनुमानगम्यत्वमेव आत्मनः आत्मनां दृश्यते। इदानीं भवतः प्रश्नः प्रथमविषये नास्ति, द्वितीयविषये अस्ति। बाह्येन्द्रियापेक्षया प्रत्यक्षत्वं चित्त्यादित्रयाणाम्, आत्मनस्तु प्रत्यक्षत्वं मनोरूप इन्द्रियेण अर्थात् आन्तरिकप्रत्यक्षेण आत्मनः प्रत्यक्षत्वं स्वीकृतम् इति वैशेषिकाणां मतस्थितिः। तर्हि प्रत्यक्षत्वं कथं सिद्धम् इति प्रश्नः भवति। प्रत्यक्षत्वं कथं न सिद्धं? प्रत्यक्षत्वं नाम इन्द्रियजन्य प्रत्यक्षविषयत्वं। मनः इन्द्रियं, मनोजन्य प्रत्यक्षं यज्जायते, अहम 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 ज्ञानी, अहम अज्ञानी, अहम क्रियावान, अहम कृतिमान, अहं करोमि इत्यादयः ये प्रत्ययाः भवन्ति, तत्प्रत्यये आत्मा अपि विषयः। प्रत्यक्षे विषये, मनोजन्य प्रत्यक्ष विषये आत्मा अपि विषयः। यदि विषयस्य प्रत्यक्षत्वं नास्ति चेत् कथं तर्हि आत्मा मनोजन्य ज्ञाने भासते, अहम् इति कथं भासते इति वैशेषिकाणां दर्शने मनोजन्य प्रत्यक्ष विषयः आत्मा इति स्वीकृतम्। अन्यतन्त्रेषु आत्मनः अनुमानगम्यत्वमेव इति नास्ति। अन्यतन्त्रेषु सर्वत्रापि आत्मनः अनुमानगम्यत्वम् इति नास्ति। क्वचित् स्यात्, परन्तु बहूनां मते, वेदान्तिनां वा मते भवतु, सांख्यमते वा भवतु, आत्मनः अनुमानगम्यत्वं नास्ति। अपरात्मनः अनुमानगम्यत्वम् अस्ति, परात्मनः अनुमानगम्यत्वम् अस्ति, परन्तु स्वात्मनः प्रत्यक्षत्वं बहुभिः स्वीकृतं। वैशेषिकैरपि स्वात्मनः प्रत्यक्षत्वमेव स्वीकृतम्। अत्र कोऽपि प्रश्नः नास्ति इति मन्ये। अस्ति वा कोऽपि प्रश्नः अधुना? नो सर, नो सर, थैंक यू। परात्मनः प्रत्यक्षत्वं नास्ति। इदानीं भवतः आत्मा अस्ति वा भवतः शरीरे इति मम तावत् अनुमेयत्वमेव, भवतः बोधात्मनः, परन्तु स्वात्मनः तावत् मम प्रत्यक्षमस्ति। सर्वेषाम् आत्मनां स्वात्मप्रत्यक्षत्वमेव, न तु अन्यात्मप्रत्यक्षत्वम्। सुवर्णस्य तैजसत्वविषये अन्यः प्रश्नः कृतः। वैशेषिके दर्शने सुवर्णस्य पार्थिवत्वं नैव स्वीकृतं, तैजसत्वमेव स्वीकृतं। तत् कथं सङ्गच्छते? तैजसत्वस्वीकारे खण्डनमन्नादिकं कथं कृतम्? अन्येषां धातूनां रजतलोहादीनामपि तैजसत्वं पार्थिवत्वं वा? अन्येषु धातुषु नैमित्तिकद्रवत्वयोगः तदेव सत्यं। तैजसमिति सुवर्णे तैजसत्वम् उदाहरणरूपेण स्वीकृतं। यदि तैजसगुणः अर्थात् धातोः तेजस्संयोगे सति तस्य रूपादि परिवर्तनं यस्य धातोः न भवति, स सर्वोऽपि धातुः अनुच्छिद्यमानद्रवत्वाधिकरणत्वात्, अनुच्छिद्यमानद्रवत्वाधिकरणं यद्यद् भवति तत्सर्वं तैजसमिति स्वीक्रियते। तत् सुवर्णं वा भवतु, रजतं वा भवतु, अन्यलोहो वा भवतु। परन्तु तत्र एकमेव द्रष्टव्यं, रजतमिति वयं न कथयामः, अपि तु तत् यदि द्रव्यम् अनुच्छिद्यमानद्रवत्वम् अस्ति चेत्, तत्र द्रवत्वं सांसिद्धिकं द्रवत्वं यदस्ति, तत् सांसिद्धिकं द्रवत्वं, तद्द्रवत्वं न नष्टं स्यात्। अथवा
पृथिव्यां तत् यथा यथा लोहः तत्र अयस्संयोग तेजस्संयोगेन तप्यते तपनकाले तस्य रूपादिकं परिवर्तनं यस्य यत्र न भवति। उदाहरणं सुवर्णे पीतिमद्द्रव्यस्य परिवर्तनं न भवति। नैमित्तिकद्रवत्वस्यापि द्रवत्वं न हीयते। तेन ज्ञायते तत्र सुवर्णं किञ्चित् द्रव्यम् अस्ति इति। अन्यथा द्रव्यान्तरसंयोगाभावे पृथिव्यां रूपपरिवर्तनादिकं जायते। द्रव्यान्तरसंयोगसद्भावेनैव प्रतिबन्धकसद्भावेनैव तद् रूपपरिवर्तनादिकं न जायते इति कारणं कृत्वा इति युक्तिं दत्त्वा तत्र धातुषु पृथिव्या सुवर्णादिधातुषु पृथिव्यासः पृथिव्यंशेन सह तेजसः अपि अंशः अस्ति यत् पृथिव्यां रूपपरिवर्तनादि कर्मणि प्रतिबन्धकं भवति प्रतिबन्धमाचरति इति तत्र अभिप्रायः अस्ति। यदि लोहान्तरेपि भवन्तः तादृशं पश्यन्ति चेत् अवश्यमेव लोहान्तरेपि तेजसगुणः तेजसत्वम् अस्त्येव, तत्र कोऽपि क्लेशः नास्ति। अङ्गीकारः सुवर्णे तैः दृष्टं, सुवर्णे अङ्गीकारः कृतः। अन्यत्रापि यदि तादृशैव धर्मः दृश्यते तत्रापि एतादृश एव अवस्थितिः अङ्गीक्रियते। अस्ति वा प्रश्नः? जी सर, धन्यवादः। तर्हि अपरः प्रश्नः, सप्तमः प्रश्नः अभिसम्बन्धस्य वैयर्थ्यं। पृथिवीत्वाभिसम्बन्धात् पृथिवी इति प्रशस्तपादभाष्यम्। पृथिवीत्व अभिसम्बन्धात् पृथिवी इति प्रशस्तपादभाष्यम्। नन्वेवं पृथिवीत्वमेव असाधारणत्वात् व्यवच्छेदसमर्थम् इत्यसमर्थ विशेषणता हेतोः दोषः न पक्षे असंभावित्व शंका परिहारार्थत्वात् तथा हि पृथ्वीत्वात् पृथ्वीयुक्ते पक्षे अस्ति न पृथ्वीयुक्ते पक्षे अस्ति नास्ति इत्याशंका न निवर्तेत। अतः समर्थम अभिसंबंध पदम। अत्र दोषः कः? अभिसंबंध शब्दः किमर्थं स्वीकृतः इति। नन्वेवं पृथ्वीत्व असाधारणत्वात् पृथ्वीत्वमेव असाधारणत्वात् व्यवच्छेद समर्थम्। पृथ्वीत्वात् पृथ्वी इति वक्तुं शक्यते। पृथ्वीत्वात् पृथ्वी किमर्थं? पृथ्वीत्वम् असाधारणधर्मः। असाधारणधर्मेण खलु द्रव्यस्य व्यवच्छेदः नाम भेदः संभवति, अन्य इतरद्रव्यभेदः संभवति। तर्हि पृथ्वीत्वमेव असाधारणरूपत्वात् असाधारणधर्मत्वात् व्यवच्छेदे द्रव्यव्यवच्छेदे समर्थं भवति। तर्हि किमर्थं पृथ्वीत्व अभिसंबन्धात् पृथ्वी इति उक्तं? केवलं पृथ्वीत्वात् पृथ्वी इति किमर्थं नोक्तम्? हेतौ कदा विशेषणं युज्यते? यदि पृथ्वीत्वात् इति केवलं हेतुः भवति चेत् तत्र कोऽपि दोषः भवति चेत् दोषवारणार्थं पृथ्वीत्वाभिसम्बन्धः इति वक्तव्यम्। अन्यथा अभिसम्बन्धशब्दः व्यर्थः भवति, तस्य कृत्याभावात् प्रयोजनाभावात्। इति प्रयोजनं वक्तव्यं भवति भाष्यकारस्य यद् वचनमस्ति तस्य प्रयोजनं वक्तव्यं भवति स्वाख्याकारस्य। अतः स कथयति न पक्षे असंभावित्वशंका परिहारार्थत्वात्। इदानीं पक्षः इयं पृथ्वी घटः पृथ्वी पृथ्वीत्वात् इति वक्तव्या, घटः पृथ्वी पृथ्वीत्वाभिसम्बन्धात् इति वक्तव्यं वा इति प्रश्नः। पक्षे असंभावित्वशंका परिहारार्थत्वात्। वस्तुतः अत्र पृथ्वीत्वादित्यनेनैव इयम् इतरभिन्ना पृथ्वी घटः पृथ्वीतरभिन्नः पृथ्वीत्वात् इत्यनेनैव हेतुना सर्वं सम्भवति। परन्तु पृथ्वीत्वाभिसम्बन्धात् इति कथनेन किं निवारितम् इति चेत् पक्षे कदाचित् पक्षे अर्थात् घटादिपक्षेषु असंभावित्वशंका परिहारार्थम् इदम् उक्तम् इति तत्र परिहारः उक्तः। असंभावित्वशंका कथं भवति? पृथ्वीत्वादिति पृथ्वीत्वयुक्ते पक्षे पृथ्वीत्वादिति यदा हेतुरुक्तः तदानीं पृथ्वीत्वम् अस्ति वा न वा इति कोऽपि प्रश्नः
प्रश्नं करोति चेत् तत् परिहारार्थं पृथिवीत्वाभिसम्बन्धात् इति अभिसम्बन्धशब्दः प्रयुक्तः। तेन किं भवति, पृथिवीत्वम् अस्ति वा न वा इति प्रश्नस्य अवसरो नास्ति। पृथिवीत्वसम्बन्धः अस्ति चेत् पृथिवीत्वम् अस्त्येव। अतएव पृथिवीत्व अभिसम्बन्धशब्देन पृथिवीत्वसमवायः तत्र दृश्यते, तस्मात् पृथिवीत्वम् अस्त्येव। पृथिवीत्वम् अस्ति चेत् इतरभिन्नत्वं तत्र भवत्येव इति रूपेण पक्षे हेतोः असंभावना शंका निरासार्थम् अभिसम्बन्धशब्दः तत्र प्रयुक्तः इति आशयः। एवञ्च हेतौ वस्तुतः हेतुप्रयोगकाले अनुमाने पृथ्वीत्वादित्येव अलम्। पृथ्वीत्व अभिसम्बन्धादित्य अभिसम्बन्धशब्दः नापेक्षितः, परन्तु शङ्कायां क्रियमाणां शङ्कापरिहाराय अभिसम्बन्धशब्दः तत्र प्रयुक्तः। शङ्कापरिहारार्थमेव उक्तं, न तु अनुमानेऽपि तस्य अभिसम्बन्धशब्दस्य प्रयोगः नापेक्षितः। अतः अनुमानं किं भवति, एतावदेव भवति, इयम् इतर पृथिवी अथवा इतर भिन्ना पृथ्वीत्वात्, तत्तु पृथ्वीत्व अभिसम्बन्धः इति। अभिसम्बन्धशब्देन पृथ्वीत्वम् असम्भावितं नास्ति, पक्षे पृथ्वीत्वम् अस्त्येव इति दर्शनमात्रम् इति अत्र भाष्यस्य अभिप्रायः वर्णितः। Any question? The answer is this, that in the anumana, in the inference, then the form of inference, you need not add prithvitva abhisambandha. Instead, you can say that iyam prithvi prithvitvat. But when somebody raises the question that in this particular paksha, whether the hetu exists or not, then the answer is abhisambandha. Yes, it exists because we have experienced the sambandha of prithvitva in this particular object. Therefore, paksha and paksha dharmata is there. Therefore, there is no problem. To answer this question, prithvitva abhisambandha shabda is used by Bhashyakara, not in the inference. In the form of inference, this word has any prayojana. That's all we can say. Yes, sir. Thank you, sir. Got it. I think these such questions really enrich the discussion. So I really thank you very much for raising such questions. अन्येषामपि अत्र अस्मिन् विषये अथवा विषयान्तरे केचन प्रश्नाः सन्ति चेत् अद्य प्रश्नान् स्वीकृत्य अद्य समापयामि। पुनः अग्रे अग्रिमपङ्क्तिषु वयम् अग्रे गच्छामः, अग्रिमसभायां वयम् अग्रे गच्छामः। Any question anybody has? अत्र यद्यपि इयं कक्षा किञ्चिदिव अग्रे कठिना एव गच्छति, यथा शास्त्रस्य सूक्ष्मविषयेषु अस्माकं प्रवेशः यथं जायते तथा तत्र इतोपि गभीराः विषयाः भवन्ति, तथा येषां शास्त्रस्य परिभाषापरिचयो न भवति तेषां किञ्चित् क्लेशः एव तेषाम् अनुभूयते। परन्तु you don't hesitate to ask any question so that I can come back and we will go into details so that we will understand very clearly the text and the matter of the text. So nobody needs to hesitate. तर्हि अस्तु, अद्य वयं कक्षायाः समापनं करिष्यामः प्रश्नोत्तरेणैव। अग्रिमकक्षायां वयं किञ्चित् अग्रे गच्छामः। अस्तु सर, धन्यवादाः सर, महान्तः आनन्दः। सर्वेभ्यः राम राम राम।